अथ 32 सर्गः। अङ्गदस्य वचः श्रुत्वा सुग्रीवः सचिवैः सह लक्ष्मणम् कुपितम् श्रुत्वा मुमोचासनमात्मवान्। स च तानब्रवीद्वाक्यम् निश्चित्य गुरुलाघवम्। मन्त्रज्ञान् मन्त्रकुशलो मन्त्रेषु परिनिष्ठितः। न मे दुर्व्याहृतम् किञ्चिन्नापि मे दुरनुष्ठितम्। लक्ष्मणो राघवभ्राता क्रुद्धः किमिति चिन्तये। असुहृद्भिर्ममामित्रैर्नित्यमन्तरदर्शिभिः मम दोषानसम्भूतान् श्रावितो राघवानुजः। अत्र तावद्यथा बुद्धिः सर्वैरेव यथाविधि भावस्य निश्चयस्तावद्विज्ञेयो निपुणम् शनैः। न खल्वस्ति ममत्रासो लक्ष्मणान्नापि राघवात् मित्रम् स्वस्थानकुपितम् जनयत्येव सम्भ्रमम्। सर्वथा सुकरम् मित्रम् दुष्करम् प्रतिपालनम्। अनित्यत्वात्तु चित्तानाम् प्रीतिरल्पेऽपि भिद्यते। अतो निमित्तम् त्रस्तोऽहम् रामेण तु महात्मना। यन्ममोपकृतम् शक्यम् प्रतिकर्तुम् न तन्मया। सुग्रीवेणैव मुक्ते तु हनूमान् हरिपुङ्गवः। उवाच स्वेन तर्केण मध्ये वानरमन्त्रिणा। सर्वथा नैतदाश्चर्यम् यत्त्वम् हरिगणेश्वर न विस्मरसि सुस्निग्धमुपकारम् कृतम् शुभम्। राघवेण तु वीरेण भयमुत्सृज्य दूरतः त्वत्प्रियार्थम् हतो वाली शक्रतुल्यपराक्रमः। सर्वथा प्रणयात् क्रुद्धो राघवो नात्र संशयः। भ्रातरम् सम्प्रहितवान् लक्ष्मणम् लक्ष्मिवर्धनम्। त्वम् प्रमत्तो न जानीषे कालम् कालविदाम्बर। फुल्लसप्तच्छदश्यामा प्रवृत्ता तु शरच्छुभा। निर्मलग्रहनक्षत्राद्यौः प्रणष्टबलाहका। प्रसन्नाश्च दिशः सर्वाः सरितश्च सरांसि च। प्राप्तमुद्योगकालम् तु नावैषि हरिपुङ्गवा। त्वम् प्रमत्त इति व्यक्तम् लक्ष्मणोऽयमिहागतः। आर्तस्य हृतदारस्य परुषम् पुरुषान्तरात् वचनम् मर्षणीयम् ते राघवस्य महात्मनः। कृतापराधस्य हितेनान्यत् पश्याम्यहम् क्षमम्। अन्तरेणाञ्जलिम् बद्ध्वा लक्ष्मणस्य प्रसादनात् नियुक्तैर्मन्त्रिभिर्वाच्यो ह्यवश्यम् पार्थिवो हितम्। इत एव भयम् त्यक्त्वा ब्रवीम्यवधृतम् वचः। अभिक्रुद्धः समर्थो हि चापमुद्यम्य राघवः। स देवासुरगन्धर्वम् वशे स्थापयितुम् जगत् न सक्षमः कोपयितुम् यः प्रसाद्यः पुनर्भवेत्। पूर्वोपकारम् स्मरता कृतज्ञेन विशेषतः तस्य मूर्धा प्रणम्य त्वम् सपुत्रः स सुहृज्जनः। राजंस्तिष्ठस्व समये भर्तुर्भार्येव तद्वशे। न राम रामानुजशासनम् त्वया कपीन्द्रयुक्तम् मनसाप्यपोहितुम्। मनोहिते ज्ञास्यति मानुषम् बलम् स राघवस्यास्य सुरेन्द्रवर्चसः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 32 सर्गः।